श्रीदुर्गायै नमः। अथ श्रीदुर्गा सप्तशती प्रथमो अध्यायः विनियोगः। ओम प्रथमचरित्रस्य ब्रह्मा ऋषिः, महाकाली देवता, गायत्री छन्दः, नन्दा शक्तिः, रक्तदन्तिका बीजम्, अग्निस्तत्त्वं, ऋग्वेदः स्वरूपं। श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ध्यानम्। ओम खड्गं चक्रगदेषु चापपरिघां शूलं भुशुण्डीं शिरः शङ्खं संदधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच। सावर्णिः सूर्यतनयो यो मनुः कथ्यते अष्टमः निशामय तदुत्पत्तिं विस्तराद गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रविः स्वारोचिषे यन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्रानि वौरसान् बभूवुः शत्रवो भूपाः कोलाविध्वंसिनस्तदा तस्य तैर्भवत् युद्धमतिप्रबलदण्डिनः न्यूनैरपि स तैर्युद्धे कोलाविध्वंसिभिर्जिताः ततः स्वपुरमायातो निजदेशाधिपो अभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः मात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापरितं तत्रापि स्वपुरे ततः ततो मृगया व्याजेन हृत्यस्वाम्यः स भूपतिः एकाकी हय्यमारुह्य जगां गहनं वनं स तत्राश्रममद्राक्षीत् द्विजवरस्य मेधशः प्रशान्तश्वपदाकीर्णं मुनिशिष्योपशोभितं तस्थौ कञ्चित् कालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरंस्तस्मिन् मुनिवराश्रमे सोऽचिन्त्य तदा तत्र मत्वा कृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्वृत्तैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मदः मम वैरी वशं यातः कान् भोगानुप्लप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं ते अद्य कुर्वन्त्यन्यमहीवृताम् असम्यगव्यशीलैस्तैः कुर्वद्भिः सततं व्ययं सञ्चितः सोऽति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः स पृष्ठस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः स शोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्य वचस्तस्य भूपतेः प्रणियोदितं प्रत्युवाच स तं वैश्यः प्रस्यावन्तो नृपम्। वैश्य उवाच समाधिर्नां वैश्योऽहम् उत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभात् साधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनं वनमभ्यागतो दुःखी निरस्तश्चाब्दबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेमम् अक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ता दुर्वृत्ताः किं नु मे सुताः। राजोवाच यैर्निरस्तो भवालुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहम् अनुवदनाति मानसम्। वैश्य उवाच एवमेतद्यथा प्राह भवान्नस्मद्गदं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यहि संत्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दिते स्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत् प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्मनस्ते स्वप्रीतिषु निष्ठुरम्। मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ समाधिर्नां वैश्यवसौ स च पार्थिव सत्तमः कृत्वा तुतौ यथा न्यायं यथा हरं तेन संविदम् उपविष्टौ कथाः काश्चिच्चक्रतुर्वैश्य पार्थिवौ। राजोवाच भगवन्स्त्वामहं प्रष्टुमिच्छामेकं वदस्व तदा दुःखाय यन्मे मनसः स्वचित्ता यत्ततां विना मम त्वं गतराज्यस्य राज्यज्ञस्वखिलेष्वपि जानत्वपि यथाज्ञस्य किमेतन् मुनिसत्तमा अयं च निकृतः पुत्रैर्दारैर्वृत्तैस्तथोज्झितः स्वजनेन च सन्त्यक्तस्तेषु हार्दि तथाप्यदि एवमेस्तथाहं च द्वावप्यतन्तदुःखितौ दृष्टदोषे अपि विषये मम त्वाकृष्टमानसौ तत्किमेतन् महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच
ज्ञानमस्ति समस्तस्य जन्तुर्विषयगोचरी विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद्रात्राबन्धास्तथा परि केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजाः सत्यं किं तु ते न हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमनत्तथोभयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गाञ्छावचञ्चसु कर्णमोक्षादृतान् मोहात् पीड्यमानानवेक्षुधा मानुषा मनुजव्याघ्रसाभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममतावर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतिः महामाया हरिश्चैषा तया समुह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृस्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगति तच्चराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वर ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं तदं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्यप्यविधीयते योगनिद्रां यदा विष्णुर्जगते कारणीकृते आस्तीर्यशेषमवजत्कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमरोधभूतौ हन्तु ब्रह्माण्मुद्यतौ सनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनम् तुष्टावे योगनिद्रां तामेकाग्रहृदयस्थितः व्योधनार्थाय हरिर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वसट्कारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्य विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वय्येतद्धार्यते विश्वं त्वय्येतत्सृज्यते जगत् त्वय्येतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगदोऽस्य जगन्मयी महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वं ईश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणवशुण्डी परिघायुधा सौम्या सौम्यतराशेष सौम्यभ्यस्त्वते सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसि तदा यया त्वया जगत्सृष्टा जगत्पात्यत्ति यो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुः शरीरग्रहणमहमीशान् एव च कारितास्ते यतो तस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वैरुदारैर्देवी संस्तुता मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नियतामच्चितो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तु मधुकैटभौ नेत्रास्य नासिका बाहु हृदयस्थथोरसः निर्गम्य दर्शनतस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः हे कारणवैश्यना ततः सददृशे च तौ मधुकैटभौ दुरात्मानावती वीर्यपराक्रमौ क्रोधरक्ते क्षणावत्तुं ब्रह्माणं जनुतद्यमौ समुत्थाय ततस्ताभ्यां युधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोस्मत्तो व्रियतामिति केशवम् श्रीभगवानुवाच भवितामद्य मे तुष्टौ मम बध्यावुभावपि किमन्येन वरेणात्र एतावद्धिवृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जहि न यत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेतिक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वै छिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्य देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ जय जय श्री मार्कंडे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये प्रथमः ओम तत्सत् सत्याः सन्तु मम यजमानस्य कामाः श्री जगदम्बार्पणमस्तु। ओम नमः चण्डिकायै। अथ द्वितीयो अध्यायः विनियोगः।
ॐ मध्यम चरित्रस्य विष्णुरऋषिः महालक्ष्मीर्देवता उष्णिक्छन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्री महालक्ष्मी प्रीत्यर्थं मध्यम चरित्र जपे विनियोगः ध्यानम् ॐ अक्षस्रकपर्शं गदेषु कुलिशं पद्मं धनुस्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननां सेवे सैरिभमर्दिनीं इह महालक्ष्मीं सरोजस्थिताम्। ॐ हरिं ऋषिरुवाच देवासुरं भूद्युद्धं पूर्णमब्धशतं पुरा महिषे असुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथावृत्तं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशाः कथयामासुरदेवाभिभवविस्तरं सूर्येन्द्राग्निनीलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान्निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वममरारि विचेषितं शरणं वः प्रपन्नाः स्मो वधस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां पञ्चासि मधुसूदनाः चकारकोपं शम्भुश्च भ्रुकुटिकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रणो वदनात्ततः निश्चक्रामहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजश्चैक्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तद्भुन्नारि व्याप्तलोकत्रयं त्विषा यद्भूषाम्भवं तेजस्ते नाजायत तन्मुखं याम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं च इन्द्रेण चाभवत् वारुणेन च जङ्घोरो नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्यो अर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्यायोस्तेजः श्रवणावनीलस्य च अन्येषां चैव देवानां सम्भवस्तेषां शिवा ततः समस्तदेवानां तेजोराशि समुद्भवां तां विलोक्य मुदं प्रापुरमरा महिषार्दिताः शूलं शूलादु निष्कृष्य ददौ तस्यै पिनाकदृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वर्णः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेसुधि वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामयिरावताद् गजात् कालदण्डाद्यमं दण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्स्मालं ददौ ब्रह्मा कमण्डलं समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं क्षीरोदश्चामलं हारमजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रैवीयकमनुत्तमम् अङ्गुलीयकरत्नानि स्मस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम् अस्त्राणिनेकरूपाणि तथा भिद्यं च दंशनम् अमलान् पङ्कजामालां शिरसिरसि चापराम् अददज्जलदिस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सूर्यपानपात्रं धनाधिपः शेषश्च सर्वनागेषु महामणिविभूषितं नागहारं ददौ तस्य धत्तेयः पृथिवीमिमाम् अन्यैरविसुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्टहासमुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नापूरितं नभः अमायतातिमहता प्रतिशब्दो महानभूत् चुक्षुभुः सकला लोकाः समुद्राश्च च कम्पिरे चचालवसुधा चेलुः सकलाश महीधराः जयति देवाश्मुदा तामुचुः सिंहवाहिनीं तुष्टुपुरमुनश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा स्मस्तं संक्षुब्धं त्रैलोक्यममरारयः सनद्धाखिलसैन्यास्ते समतस्तुर्दायुधाः आह किमिददिति क्रोधादा भास्य महिषासुरः अभ्यधावत् तं शब्दं शेषैर्सुरैर्वृतः स ददर्श ततो देवीं व्याप्तलोकत्रयां त्विषा पादाक्रान्त्या नतोभुवं किरीटोल्लिखिताम्बरां क्षोभिता शेषपातालां धनुर्ज्यानिः स्वनेनताम्
दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रवृत्ते युद्धं तया देव्यासुरदिशां शस्त्रास्त्रैर्बहुधा मुक्तैरादिदिगन्तरं महिषासुरसेनानि चिक्षुराख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्विताः रथानामितैः षड्भिरुद्राख्यो महासुरः अयुध्यता युतानां च सहस्रेण हनुः पञ्चाशद्भिश्चनियुतैरसिरोमा महासुरः अयुतानां शतैः षड्भिर्भास्कलो युधेरणे गजवाजी सहस्रौघैरनेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन् युध्यत बिडालाख्यो युतानां च पञ्चाशद्भिर्थायुतैः युयुधे संयुगे तत्र रथानां परिवारिताः अन्ये च तत्रायुत्सो रथनागहैर्विताः युयुधुः संयुगे दिव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तीनां तथा हयानां च वृतो युद्धे तत्राभून् महिषासुरः तोम्रैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे दिव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षिभुः शक्तिः केचित् पाशांस्तथा परे देवीं खड्गपरहारैस्तु तेतां हन्तुं प्रचक्रमुः साविदेवी ततस्तानि शस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राणि चेश्वरी सोऽपि क्रुद्धो दुत्सटो देव्यावाहन केसरी चचारासुरसैन्येषु वनेष्वेव हुताशनाः निःश्वासान् मुमुचीयांश युध्यमानारण्यम्बिका तैव सद्यः सम्भूता गणाः शतसहस्रशः युयुधुस्ते परशुभिर्भिन्दिबालाशपट्टिशैः नाशयन्तो असुरगणान् देवी शक्तिपबृंहिताः अवादयन्त पटहान् गणाः शङ्खास्तथा परे मृदङ्गाशितथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादेभिश्च शत्सो निजघान् महासुरान् पातयामास चैवान्यान् घण्टासून् विमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयत् केचिद्विधा कृता तीक्ष्णैः खड्गपातैस्तथा परे विपोथितानि पातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरं मुशिलेन भृशं हताः केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तराः शरौघेण कृताः केचिद्रणाजिरे शेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनाः केषाञ्चिद् बाहवश्चिन्नाश्चिन्ग्रीवास्तथा परे शिरांसि पेतुरन्ये मन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरूर्व्या महासुराः एकबाहक्षिचरणाः केचिद्दिव्याद्विधा कृताः छिन्नेऽपि चानि शिरसि पतिताः पुनरुत्थिताः कबन्धायुधुर्दिव्या गृहीत परमायुधाः ननृतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाशिन् शिरसः खड्गशक्तिष्टिपाणयः तिष्ठ तिष्ठेति भासन्तो देवी मन्ये महासुराः पातितैरथनागाश्वर असुरैश्च वसुन्धरा अगम्या सा भवतत्र यत्राभूत् महारणः शोणितौघा महानद्यः सद्यस्तत्र प्रसुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यम् असुराणां तथाम्बिका नीनेक्षयं यथावह्निस्तृणदारु महाचयं स च सिंहो महानादमुत्सृजन्धुतकेसरः शरीरेभ्यो मरारेणामसूनिव विचिन्वते दिव्यागणैषितैस्तत्र कृतं युद्धं महासुरैः यथैषां तु सुरदेवाः पुष्पवृष्टिमुचो दिवि ॐ जय जय श्री मार्कंडे पुराणे सावर्णिके मन्वंतरे देवी महात्म्ये द्वितीयः ओम तत्सत् सत्याः सन्तु मम यजमानस्य कामाः श्री जगदम्बार्पणमस्तु। अथ तृतीयोऽध्यायः ध्यानम्। ॐ उद्यद्भानुसहस्रकान्तिमरुण क्षौमां शिरो मालिकाम् रक्तालिप्तपयोधरां जपवटीं विद्यामभेतिं वरं हस्ताब्जैरदधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियं देवीं बद्धहिमांशुरत्नमुकुटां वन्दे रविन्दस्थिताम्। ओम ऋषिरुवाच निहन्यमानं तत्सैन्यम् अवलोक्य महासुरः सेनानि चिक्षुरः कोपाद्य योद्धुं थाम्बिकां स देवीं शरवर्षेण ववर्ष समरे असुरः यथा मेरुगिरेः शृङ्गं तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघान् तुर्गान् बाणैरयन्तारं चैवाजिनां चिच्छेद च धनु सद्यो धनुं चाति समुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वा नमाशुगैः स छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरो वसुरः सिंहमाहत्य खड्गेण तीक्ष्णधारेण मूर्धनि आजघान् भुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पभालनृपनन्दन ततो जगराह शूलं स कोपादर्णलोचनः चिक्षेप च ततस्तत्तु भद्रकाल्य महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा तदा पतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधातेन नीतं स च महासुरः
हते तस्मिन् महावीर्ये महिषस्य चमूपतौ आजगाम गजारूढश्चाम्रस्त्रिदशार्दनः सोऽपि शक्तिं ममोचाथ दिव्यास्तामम्बिका द्रुतं हुङ्काराभिहतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणैस्तदपि साच्छिन्नत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणा युध्यमानो ततस्तौ तु तस्मान्नागान्महीं गतौ युयुधाते अतिसंरब्धौ प्रहारैरतिदारुणैः ततो वेगात् खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रश्च रणे दिव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्ण्यामास चोद्धतं वास्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्तकम् उग्रास्यमुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्यासि नाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरैर्नीन्येयमक्षयम् एवं संसीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रास्यामास्तान् गणान् कांश्चितुण्डप्रहारेण खुरक्षेपैस्तथापरान् लाङ्गूलताडिताश्चान्या चिङ्गाभ्यां च विदारितान् वेगेन कांश्चित् परान्नादेन भ्रमणेन च निःश्वासपवने नान्यान् पातयामास भूतले निपात्य प्रमथानेकमभ्यधावत्सुवसुरः सिंहमहन्तु महादेव्याः कोपं चक्रे तदम्बिका सोऽपि कोपान् महावीर्य खुरक्षुण्ण महितलः शृङ्गाभ्यां पर्वतानोच्चांश्चिक्षेप च ननाद च वेगभ्रमण विक्षुण्ण महितस्य विशीर्यत लाङ्गुलेन हतश्चाब्धैः प्लावयामास सर्वतः धौतशृङ्गविवेनाश्च खण्डं खण्डं ययुर्घनाः श्वासानिलास्ताः शत्सो निपेतुर्नभसोऽचलाः इति क्रोधसमाधमातमापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदा करोत् सा क्षिप्त्वा तस्य वै पाशं तं बबन्ध महासुरं तत्याजमाहि संरूपं सोऽपि बद्धो महामृधे ततः सिंहो भवत् सद्यो यावत् तस्याम्बिका शिरः छिन्नत्ति तावत् पुरुषः खड्गपाणिरदृश्यत तदेवाशु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं तं च कर्षज गर्ज च कर्षतस्तु करं देवी खड्गेन निर्कृन्तत ततो महासुरो भूयो माहिषं वपुरास्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं तदा क्रुद्धा जगन्माता चण्डिकापानमुत्तमं पपौ पुनः पुनश्चैव जहासारणलोचना ननर्धचासुरः सोऽपि बलवीर्यमदुद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रति भूधरान् सा च तान् प्रहितांस्तेन चूर्णयन्ति शरोत्करैः उवाच तमदोधूतमुखरागाकुलाक्षरं देवी उवाच गर्ज गर्ज क्षणमूढ मधु यावत् पिबाम्यहं मया त्वयि हते यत्रैव गर्जिष्यन्त्यांशु देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताड्यत ततः सोऽपि पदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीत् देव्या वीरेण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना दिव्या शिरश्छित्त्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशतत् प्रहर्षं च परं जगमुः सकला देवतागणाः तुष्टुवुस्तां सुरादेवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरो गणाः ॐ जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे तृतीयः ॐ तत्सत् सत्याः सन्तु मम यजमानस्य कामाः श्रीजगदम्बार्पणमस्तु। अथ चतुर्थोऽध्यायः ध्यानम्। ॐ कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैः रुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्ते ध्यायेद दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामहे सेवितां सिद्धिकामहे। ॐ ऋषिरुवाच शक्रादयः सुरगणा निहते यते वीर्ये तस्मिन् दुरात्मनि सुरारिबले च दिव्या तां तुष्टवुः प्रणते नम्रशिरोधरांशा वाग्भिः प्रहर्षपुलकोदगमचारुदेहः दिव्या यया तत्मिदं जगदात्मशक्त्या निशेषदेवगणशक्तिः समूहमूर्त्या तामम्बिकामखिलदेवमहर्षि पूज्यां
भक्त्या नताः स्म विदधातु शुभानि सा नः यस्याः प्रभावमतुलं भगवान् अनन्तो ब्रह्मा हरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिल जगत परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु या श्रीः स्वयं सुकृतिनां भवने स्वलक्ष्मीः पापात्मनां कृतधियां हृदये सुबुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नताः स्म परिपालय देवि विश्वम् किं वर्णयां तव रूपमचिन्त्यमेतात् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवे सुचरितानि तवाद्भुतानि सर्वेषु दिव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहराधिविरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतम् अव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे त्वमत एव जनैः स्वधा च या मुक्तिहेतुर्विचिन्त्य महाव्रता त्वम् अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरसमस्तदोषैर्विद्यासि सा भगवते परमा हि देवी शब्दात्मिकासु विमलरज्ञजूसां निधानम् उद्गीतरम्यपदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीः कैटभारे हृदयैककृता देवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटे करालम् उद्यच्छ साङ्कसदृशच्छवियन्न सद्यः प्राणान् मुमोच महिषास्तदतीव चित्रम् कैरजीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवते भवाय सद्यो विनाशयसि कोपवते कुलानि विज्ञातमेतदधुनैव यदास्तमेता नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदे सुधनानि तेषां यशांसि न च सेदति धर्मवर्गः धन्यास्तेव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्म नित्यादृतः प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रये अपि फलदाननुदेवि तेन दुर्गैः स्मृता हर्षिभीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि दारिद्र्य दुःखभयहारिणी का त्वदन्या
सर्वोपकारकरणाय सदार्द्रचित्ता एभिर्हतैर्जगतुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं संग्राम मृत्युम् अधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरा नरेषु यत् प्रहिणोऽस्ति शस्त्रम् लोकान् प्रयान्तु रिपवो अपि हि शस्त्रपूता इत्थं मतिर्भवति ते स्वपि तेति साध्वी खड्गप्रभा निकरविस्फुरणैस्तथोग्रहे शूलाग्रकान्तिनिवहेन दृशो सुराणाम् यन्नागता विलयमंशुमदेन्दुखण्डा योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतद्विचिन्त्यमतुल्यमन्यैः वीर्यं च हन्त्रिहृतदेव पराक्रमाणाम् वैरिष्वपि प्रकटितैव दया त्वेत्थं केनोपमा भवतु ते अस्य पराक्रमस्य रूपं च शत्रुभयकार्यते हारिकुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनितेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तमस्माकमनुमदसुरारिभवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानिः स्वनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि वै रक्षास्मास्तथा भुवं खड्गशूलगदादीनि यानि चास्त्राणि ते अम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या स्मस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसाद सुमुखी स्मस्तान् प्रणतान् सुरान् देवी उवाच व्रियतां त्रिदशाः सर्वे यदस्मत्तो विवाञ्छितं देवाऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरोदयस्त्वयास्माकं महेश्वरी संस्मृता त्वं नो हिंसेथाः परमापदः यश्च मरत्यहस्तवैरे स्तुष्यते मलानने तस्य वित्रद्धे विभवैर्धनदारादिसम्पदां वृद्धयस्मत्प्रसन्ना त्वं भवेथाः सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता दिव्यैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप इतेत कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहात् सा समुद्भूता यथाभवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुस्व मयाख्यातं यथावत् कथयामि ते हरिं ॐ जय जय श्री मार्कंडे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये चतुर्थः ओम तत्सत् सत्याः सन्तु मम यजमानस्य कामाः श्री जगदम्बार्पणमस्तु। अथ पंचमो अध्यायः विनियोगः। ओम अस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्वं सामवेदः स्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम् ओम घंटा शूलहलानि शङ्खमुसले चक्रं धनुः सायकं हस्ताब्जैरदधतिं घनान्तविलसा चेतांशुतुल्यप्रभां
गौरी देहसमुद्भवां त्रिजगताम् आधारभूतामः पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनी शुम्भादिदैत्यार्दिनी। ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागा च ऋतामद्बलाश्रयात् तावेव सूर्यतां तद्वदधिकारं तथैन्दवं कौवीरमथयाम्यं च चक्राते वरुणस्य च तावेव पवनरद्धिं च चक्रतवनिः कर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः ऋताधिकारा स्त्रीदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्य पराजितां तयास्माकं वरो दत्तो यथापत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नागेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुभुः। देवाऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मतां रौद्रायै नमो नित्यायै गौर्यै धात्यै नमो नमः ज्योत्स्नायै चेन्दूरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कूर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनित्यभिधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्ति देव्यै नमो नमः। चितिरूपेण या कृत्स्नमेतद् व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुतासुरैः पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिने सुसेविता करोतु सा नः शुभहेतुरेश्वरे शुभानि भद्राण्यभिहन्तु चापदः। या साम्प्रतं चोद्धतदैत्यतापितैरस्माभिरेषा च सुरैरनमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्ते विनम्रमूर्तिभिः। ऋषिरुवाच
एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्यायतो ये जानभ्यानिपनन्दन सा ब्रवीत्तान् सुरान् शुभ्रोर्भवद्भिः स्तूयते यत्र गा शरीरकोशतश्चास्याः समुद्भूता ब्रवीच्छिवा स्तोत्रमवैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्य तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णाभूत् सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्य शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्री महाराज भासयन्ति हिमाचलं नैव तादृक् क्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यतां च सुरेश्वर स्त्रीरत्नमती चार्वङ्गी द्योतयन्ती दिशस्तुषा साधु तिष्ठति दैतेन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैः स्रवाहयः विमानमहंस संयुक्तमेतत्तिष्ठति ते अङ्गणे रत्नभूतमिहानीतं यदा सिद्ध्वे दस्वद्भुतं निधीरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीं ददौ चाब्धिर्मालामलानपङ्कजां छत्रं ते वारुणं गेहे काञ्चनस्रावि तिष्ठति तथायं सिन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदानां शक्तिरीश त्वया हृता पाशः सलिलराजस्य भ्रातुस्तपरिग्रहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यम् अग्निशौचे च वाससि एवं दैतेन्द्ररत्नानि समस्तान्यर्हितानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। ऋषिरुवाच निशम्येति वचः शुम्भः स तदा चण्डमुण्डयोः प्रीसयामास सुग्रीवं दूतं दिव्यमहासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभयति सम्प्रीत्य तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा देवी तां तथा प्राह सलक्षणं मधुरया गिरा दूतौ उवाच देवी दैतेश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाश्मीहागतः अव्याहताज्ञः सर्वासु यः सदा ये देवयोनिषु निर्जिताखिलदैत्यारीः स यदाह शृणुष्वदद मम त्रैलोक्यम् अखिलं मम देवावशानुगाः यजने भागानं सर्वानुपासनामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनं क्षीरोद्मथनोद्भूतम् अश्वरत्नं ममामरैः उच्चैः स्रवससंज्ञं तत्प्रणिपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयं मां वा ममानुजं वापि निशुम्भमुरुविक्रमं भजतं चञ्चलापाङ्गे रत्नभूतासि वै यतः परमैश्वरं मतलं प्राप्स्यसि मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज। ऋषिरुवाच इत्युक्त्वा सा तदा देवी गम्भीरान्तः स्मिता जगौ दुर्गा भगवती भद्रा ययेदं धार्यते जगत् देवी उवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत् प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयताम् अल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति सङ्ग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके स मे भर्ता भविष्यति तदा गच्छतु शुम्भो अत्र शुम्भो वा महासुरः मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु। दूत उवाच अवलिप्तासीमेवं त्वं देवी ब्रूहि ममागृतः त्रैलोक्ये कः पुमांस्तिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवा न वै युधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्रीत्वमेकिका इन्द्रादयः सकला देवास्तस्थूरैषां न संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रयास्यसि तन्मुखं सा त्वं गच्छ मयिवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षणनिर्धूतगौरवामा गमिष्यसि। देवी उवाच एवमेतद् शुम्भो निशुम्भश्चाति वीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा स त्वं गच्छ मयिवोक्तं ते यदि तत्सर्वमादृताः तदा चक्ष्वा सुरेन्द्राय स च युक्तं करोतु तत्। ओम जय जय श्री मार्कंडे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये पंचमः ओम तत्सत् सत्याः सन्तु मम यजमानस्य कामाः श्री जगदम्बार्पणमस्तु। अथ षष्ठोऽध्यायः ध्यानम्। ॐ नागाधेश्वरविष्टरां फणिफणो तंसोरुरत्नावले भास्वाद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासितां माला कुम्भकपालनीरजकरां चन्द्रार्धचूडां परां
सर्वगेश्वर भैरवाङ्कनिलयां पद्मावतीं चिन्तये पद्मावतीं चिन्तये। ॐ ऋषिरुवाच इत्याकर्णे वचो दिव्याः सदूतोमर्षपूरिताः समाचष्ट समागम्य दैत्ये राजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरराट् ततः सक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनं हे धूम्रलोचनाशु त्वं सौसैन्य परिवारितः तामानय बलात् तुष्टां केशाकर्षणविफलां तत्परित्राणदः कश्चिद्यदि वो तिष्ठे अपरः स हन्तव्यो अमरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृतः षष्ठया सहस्राणामसुराणां द्रुतं ययौ स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगातोच्चैः प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत् प्रीत्यादय भवति मद्भरतार्मुपश्यति ततो बलान्नयामे स कैशाकर्षणविफलां। देवी उवाच दैतेश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं तथा किं ते करोम्यहम्। ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्तामसुरो धूम्रलोचनः हुङ्कारेण तं भस्मसाचकाराम्बिका ततः अथ क्रुद्धं महासैन्यमसुराणां तथाम्बिका बवर्ष सायकैस्तीक्ष्णैस्तथा शक्तिपरश्वधैः ततो धुत्सटाः कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो दिव्याः स्ववाहनः कांचित् कर्परहारेण दैत्यानासीन् चापरान् आक्रम्य चाध्रेणान्यान् स जघान् महासुरान् केषाञ्चित् पाटयामास नखैः कुष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहु शिरसः कृतास्तेन तथा परे पपौ च रुधिरं कुष्ठादन्येषां धृतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा दिव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं दिव्या निहतं धूम्रलोचनं बलं च क्षयितं कृत्स्नं देवी केसरिणा तदा चुगोपदैत्यादिपतिः शुम्भः परस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत् गत्वा च सा समानीयतां लघु केशे स्वाकृस्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तां थाम्बिकाम्। ॐ जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये षष्ठः। ओम तत्सत् सत्याः सन्तु मम यजमानस्य कामाः श्री जगदम्बार्पणमस्तु। अथ सप्तमो अध्यायः ध्यानम्। ओम ध्यायेयं रत्नपीठे शोककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कल्हाराबद्धमालां नियमितविलसा चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालां चित्रकोद्भासि भालाम्। ॐ ऋषिरुवाच आज्ञपतास्ते ततो दैत्या षण्डमण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्यता विधाः ददृशुस्ते ततो देवी मेषधासां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुमुद्यमं चक्रुर्दिताः आकृष्टचापासिद्धरास्तथान्ये तत्समीपगाः ततः कोपं चकारोच्चैरम्बिका तानरेण प्रति कोपेन चास्य वदनम् असीवर्णं बहुतदा भ्रुकुटीकुटिला तस्य ललाटफलकादृतं कालीकरालवदना निष्क्रान्ता सिपाशिनी विचित्रखड्वाङ्गधरा नरमाला विभूषणा द्वीपी चर्मपरिधाना शुष्कमासाति भैरवा अतिविस्तारवदना जिह्वाललन भीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारेणामभक्षत तद्बलं पार्ष्णिग्रहाङ्कुशग्राह्योद्घण्टास्मन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव युद्धं तुरगैरथं सारथिना सह निक्षिप्य वक्त्रे दशनैश्चर्वयन्त्यति भैरवम् एकं जग्राह केशीषु ग्रीवायामत्चापरं पादेनाक्रम्य चैवान्यमुरसान्यं पोथयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राह हरुषा दशनैर्मथितान्यपि बलिनां तद्बलं सर्वम् असुराणां दुरात्मनां ममर्दा भक्ष्य चान्यानन्यस्ताडय तथा असिना निहताः केचित् खड्वाङ्गताडिताः जगमुर्विनाशमसुरा दन्ताग्राभितास्तथा क्षणेन तद्बलं सर्वम् असुराणां निपातितं
दृष्ट्वा चण्डोभिदुद्रां तां कालीमतिभीषणां शर्वर्षैर्महाभीमैर्भीमाक्षीं तामहासुरः छादयमास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः तानि चक्राणि नेकानि विष्मानानि तन्मुखं बभूर्यथार्कबिम्बानि सुबहूनि घनोदरं ततो जहासातिरुषा भीमं भैरवनादिनी कालिकरालवक्त्रान्त दुर्दशदशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डं धावत गृहीत्वा चास्य केशेषु शिरस्तेनासिना छिन्नत् अथ मुण्डोऽभिधावतां दृष्ट्वा चण्डं निपातितं तमप्यपादयद्भूमौ सखड्गाभिहतं रुषा हतशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितं मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरं शिरचण्डस्य काले च गृहीत्वा मुण्डमेव च प्राह चण्डाटहासं मिश्रमभित्य चण्डिकां मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिरुवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकावचः यस्मात् चण्डं च मुण्डं च गृहीत्वा तमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि। ओम जय जय श्री मार्कंडे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये सप्तमः। ओम तत्सत् सत्याः सन्तु मम यजमानस्य कामाः। श्री जगदम्बार्पणमस्तु। अथ अष्टमोऽध्यायः ध्यानम्। ओम अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादेभिरावृतां मयूखैः रहमित्येव विभावये भवानी रहमित्येव विभावये भवानी। ओम ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षैतेष्वसुरेश्वरः ततः कोपपराधेन चेताः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः सरशीतिरुदायुधाः कम्बूनां चतुर्शीतिर्निर्यान्तु स्वबलैर्वृताः कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया कालकादौरहृदा मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्य सुरपतिः शुम्भो भैरवशासनः निर्जगां महासैन्य सहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं ज्यासुनैः पूरयामास धरणी गगनान्तरं तदा सिंहो महानादमतीव कृतवान् नृप घण्टासुनेन तन्नादमम्बिका चोपप्रीहयत् धनुर्जा सिंह घण्टानां नादापूर्तिदिङ्मुखा निनादैर्भीषणैः कारे जिज्ञे विस्तारितानना तम निनादमुपसृत्य दैत्यसैन्यैश्चतुर्दिशं देवी सिंहस्तथा काले सरोसैः परिवारिताः एतस्मिन्नन्तरे भूप विनाशाय सुरदिशां भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यः विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेवी तच्छक्ति असुरान्यद्धुमाययुः हंसिक्विमानाग्रे साक्षशूद्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि सा विधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना यद्धुमभ्याय दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवे शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशारङ्ग खड्गस्ताभ्युपाययौ यजनिवरामतलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहिं बिभ्रति तनुम् नारसिंह सिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सटाक्षे क्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवेन्द्रे गजराजो परिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुराः शीघ्रं मम प्रीत्याः चण्डिकाम् ततो देवी शरीरात्तो विनिष्क्रान्तातिभीषण चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा चाह धूम्रजटिलमीशानमपराजिता दूततं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयात् पातालं यदि जीवितुमिच्छद बलावलेपादच्चेद् भवन्तो यदुकाङ्क्षिणः तथा गच्छत तृप्यन्तो मशिवाः पिशितेन्वः यतो निक्तो दौतेन तया दिव्या शिवः स्वयं शिवदूतिते लोके अस्मिस्ततः साख्यातिमागता देवी श्रुत्वा वचो दिव्याः शर्वाख्यातं महासुराः अमरसा पूरिता जगमुर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे शरशक्तिष्टिविष्टिभिः ववर्सुरतामरसास्तां देवी ममरार्यः सा च तान् प्रहितान् बाणान् शूलशक्तिपरश्वधान् चिच्छेदलीलया दमात् धनुर्मुक्तैर्महेशुभिः
तस्या गतस्तथा काले शूलपात् विदारितान् खट्वाङ्गपोत्थितांश्चारीन् कुर्वती व्यचर तदा कमण्डलो जलाक्षे पथवीर्यान् हतौजसः ब्रह्माणि चाकरो शत्रून् येन येन स्म धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याजङ्घान् कौमारी तथा शक्त्यातिगोपना ऐन्द्रिकुलशपातेन शत्सो दैत्यदानवाः पीतुर्विदारिताः पृथिव्यां रुधिरौघप्रवर्षिणाः तुण्डप्रहार विध्वस्ता दंष्ट्राग्र अक्षतवक्षसः वाराहमूर्त्या न्यापतश्चक्रेण च विदारिताः नखैर्विदारिताश्चान्यान् भक्षयन्ति महासुरान् नारसिंही चचाराजो नादापूर्ण दिगंबरा चण्डाट्टहासिरसुराः शिवदूतेऽभिदूषिताः पेतुः पृथिव्यां पतितांस्तांश्खादात् सा तदा इति मात्रे गणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेषुर्दिवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् युद्धमभ्याय क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः युधे स गदापाणिरिन्द्रशक्त्या महासुरः ततश्चेन्द्रे स्ववज्रेण रक्तबीजम् अताड्यत कुलिशेनः तस्याशु बहुसुस्राव शोणितं समुतस्थुस्ततो युद्धास्ताद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद् रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृवीर्यत्युग्रशस्त्रपातादिभीषणं पुनश्च वज्रपातेन क्षतमस्य शिरो यदा बवाह रक्तं पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रितमसुरेश्वरं वैष्णवी चक्रभिन्नस्य रुद्रस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जगान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदया दैत्यः सर्वा इव हन्त पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्य हतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघस्तेना संचतशोऽसुराः तैश्चासुराश्रिगसम्भूतैरसुरैः सकलं जगत् व्याप्तमासी ततो देवा भयमजगमुरुत्तमं तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपाद संभूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीक्षतं वक्त्रेणानेन वेगिना भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीण रक्तो गमिष्यति भक्ष्यमाणा स्वयाचोग्रा न चोत्पत्स्यन्ति चापरे इति क्त्वा तां ततो देवी शूलिना विजघानतं मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो सा वाजघानाद् गदया तत्र चण्डिकां न चास्या वेदनां चक्रे गदापातोऽल्पिकामपि तस्याः तस्य देहात् बहुशुस्राव शोणितं यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीचति मुखे समुद्गता यस्य रक्तपातान् महासुरा तान् शिखादात् चामुण्डा पवौ तस्य च शोणितं देवी शूलेन वज्रेण बाणैरसिभिररिष्टिभिः जघान रक्तबीजं तं चामुण्डापीतशोणितं स पपात महीपृष्ठे शस्त्रसङ्गसमाहतः नीरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलं वापुस्त्री दशान्नृप तेषां मात्रे गणो जातो नर्ता शृङ्गमदुद्धतः ॐ जय जय श्री मार्कंडे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये अष्टमः ओम तत्सत् सत्याः सन्तु मम यजमानस्य कामाः श्री जगदम्बार्पणमस्तु। अथ नवमो अध्यायः ध्यानम् ओम बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभराणमिन्दुशकलाभरणं त्रिनेत्रा मरधाम्बिकेशमनिशं वपुराश्रयामि। ॐ राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम दिव्याशर्तमाहात्म्यं रक्तबीजवधाश्रितं भूयश्च छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चाति कूपनः। ऋषिरुवाच चकारकोपमतलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हते स्वनेषु चाहवे हन्यमानं महासैन्य विलोक्यमर्षमुद्वहन् अभ्यधावन्निशुम्भो अथ मुख्यया सुरसेनया तस्या कृतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्ठपुटाः क्रुद्धा हन्तुं देवीमुपाययुः आजगां महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः ततो युद्धमतीवासि दिव्याशुम्भनिशुम्भयोः शर्वर्षमतीवोग्रं मेघयोरिव वर्षतोः चिच्छिदास्तांश्रास्ताभ्यां चण्डिका स्वशरोत्करैः ताड्यामास चङ्गेषु शस्त्रौघैर्सुरेश्वरौ निशुम्भो निशिदं खड्गं चर्मचादाय सुप्रभम् अताड्यन् मूर्धनि सिंहं दिव्यवाहनमुत्तमं ताडिते वाहने देवी क्षुर्प्रेणासिमुत्तमं निशुम्भस्याशु चिच्छेद चर्मचाप्यष्टचन्द्रकं छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेप्स्वसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागतां
कुपादमातो निशुम्भोऽथ शूलं जग्राह दानवः आयान्तं मुष्टिपादेन देवी तच्चाप्यचूर्णयत् आविध्यात् गदां सोऽपि चिक्षेव चण्डिकां प्रति सा विदिव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशुहस्तं तं आयान्तं दैत्यपुङ्गवम् आहत्य देवी बाणोभैर्पातयत भूतले तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकां स रथस्थस्तथात्युच्चैर्गृहीत परमायुधैः भुजैरष्टाभिर्तुल्यैर्व्याप्य शेषं नभः तमायान्तं समालोक्य देवी शङ्खं वादयत् ज्या शब्दं चापि धनुष्कारातिदुस्सहं पूरयामास कगभो निजघण्टा सुनीन च समस्तदैत्यसैन्यानां तेजोपदविधायिना तथा सिंहो महानादेस्त्याजितव महामदेः पूरयामास गगनं गां तथैव दिशो दश ततः काले समुत्पत्य गगनं क्षमां ताडयत् कराभ्यां तन्निनादेन प्राकस्वनास्ते तिरोहिताः अट्टाटहासं शिवं शिवदूते चकारः तैः शब्दैर्सुरास्त्रेषु शुम्भः कोपं परं ययौ दुरात्मतिष्ठतिष्ठेति व्याजहारम्बिका यदा तदा जैत्यभीतिं दिव्यराकाशसंस्थितैः शुम्भेनागत्या शक्तिर्मुक्ता ज्वालाति भीषणा आयान्ति वह्निकूटाभासा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घातनिः सोनो घोरो जितवानवनीपते शुम्भमुक्ताञ्छरान् देवी शुम्भस्तत्प्रहिताञ्छरान् चिच्छेद स्वश्रैरुग्रैः शतशोऽथसहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजघान्तं सतताभिहतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मकः आजघान शरैर्देवीं कालीं केसरीणं तथा पुनश्च कृत्वा बाहुना मयुतं धनुजेश्वरः चक्रायुद्धेन दितिजश्चार्यमाश्चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेद तानि चक्राणि स्वशरैः सायकांश्च ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वै हन्तुं दैत्यसेना समावृतः तस्यापतत एवाशु गदां चिच्छेद चण्डिका खड्गेन शितधारेण स च शूलं समाददे शूलहस्तं समायान्तं निशुम्भमरार्दनं हृदि विव्याध शूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्निःसृतोपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य सुनवत्ततः शिरश्चिच्छेद खड्गेन ततो सावपतत् भुवि ततः सिंहश्च खादोग्रं दष्टाक्षन् शिरोधरान् असुरांस्तान् सदा काले शिवदूती तथा परान् कौमार्यशक्ति निर्भिन्नाः केचिन्नेषुर्महासुराः ब्रह्माणि मन्त्रपूतेन त्वेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे वराहितुण्डघातेन केचिचूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्या दानवाः कृताः वज्रेण चैन्द्रियस्ताग्र विमुक्तेन तथा परे केचिद्विनेषुरसुराः केचि नष्टा महाहवात् भक्षिताश्चापरे काले शिवदूती मृगाधिपैः ओम जय जय श्री मार्कंडे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये नवमः ओम तत्सत् सत्याः सन्तु मयि यजमानस्य कामाः श्री जगदम्बार्पणमस्तु। अथ दशमोऽध्यायः ध्यानम् ओम उत्तप्त हेमरुचिरां रविचन्द्रवह्ने नेत्रां धनुश्रुताङ्कुशपाशशूलं रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम्। ओम ऋषिरुवाच निशुम्भं नियतं दृष्ट्वा भ्रातरं प्राणसंयुतं हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलावलेपात् तुष्टेतुं मा दुर्गे गर्वमावह अन्यासं बलमाश्रित्य युध्यसे याति मानिनी। देव्युवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्यैता दुष्टमय्येव विशन्त्यो मदविभूतयः ततः स्मस्तास्ता देव्यो ब्रह्माणि प्रमुखालयं तस्या दिव्यास्तनौ जगमुरेकैवासि ददाम्बिका। देव्युवाच अहं विभूत्य बहुभिरीहरूपैरिदा स्थिता ततः संहृतं मयिकैव तिष्ठाम्याजौ स्थिरो भव। ऋषिरुवाच ततः प्रववृत्ते युद्धं दिव्यः शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणं शर्वर्षैः शीतैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धं भूद्भूयः सर्वलोकभयङ्करं दिव्यान्यस्त्राणि शत्सु मोचेयान्नथाम्बिका बभञ्जतानि दैतेन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरि बभञ्जलीलैव उग्रहुङ्कार उच्चारणादिभिः ततः शरशतैर्देवीमाच्छादयत् स्वसुरः सा विदत्कुपिता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दैतेन्द्रस्तथा शक्तिमथाददि चिच्छेददेवी चक्रेण तामकस्य कुरे स्थितां ततः खड्गमुपादाय शतचन्द्रं च भानुमत् अभ्यधावत् तदा देवीं दैत्यानामधिपेश्वरः तस्यापतत एवाशु खड्गं चिच्छेद चण्डिका धनुर्मुक्तैः शीतैर्बाणैश्चर्मचार्ककरामलं
हताश्वः स ददादैत्यश्चिन् धन्वा विसारथिः जग्राहमुदगरं घोरम् अम्बिका निधनुद्यतः चिच्छेदापततस्तस्य मुदगरं निशितैः शरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् स मुष्टिं पातयामास हृदये दैत्यपुङ्गवः दिव्यास्तं चापि सा देवी तलेनोरस्य ताड्यत् तल्प्रहाराभियतो निपपातमहि तले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्य चैर्देवीं गगनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका युद्धं के ददा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्धमुनिविस्मयकारकं ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेप धरणी तले सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि सगतासु पपातूर्व्यां देवी शूलाग्रवीक्षतः चालयन् सकलां पृथिवीं साब्धिद्वीपां सपर्वताम् ततः प्रसन्नम् अखिलं दहते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवाप निर्मलं च भवन्नभः उत्पात्मेघाः सोल्काये प्रागासंस्ते शमं ययुः सरितो मार्गवाहिन्यस्दासंस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वा ललितं जगुः अवादयस्तथैवान्ये ननृतुश्चाप्सुरोगणः बभूः पुण्यस्तथा वाताः सुप्रभो भूद्दिवाकरः जज्जलुश्चाग्नयः शान्ताः शान्तादिग्जनितस्वनाः ॐ जय जय श्री मार्कंडेय पुराणे सावरणी के मन्वंतरे देवी महात्म्ये दशमः ओम तत्सत् सत्याः सन्तु मम यजमानस्य कामाः श्री जगदम्बार्पणमस्तु। अथ एकादशोऽध्यायः ध्यानम्। ओम बालरवेद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदां कुशपाशाभीतिकरां प्रभजे भुवनेशीं भीतिकरां प्रभजे भुवनेशीम्। ॐ ऋषिरुवाच देव्या हते तत्र महासुरेन्द्रे सेन्द्राः सुरावह्नि पुरोगमास्तां कात्यायनीं तोष्टुवरिष्ठलाभात् विकाशि वक्त्राब्ज विकाशिताशाः देवी प्रपन्नार्ते हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरी पाहि विश्वं त्वमीश्वरी देवी चराचरस्य आधारभूता जगतस्त्वमेका महेश्वरूपेण यतः स्थितासि अपां स्वरूपस्थितया त्वय्येत दाप्यायते कृत्स्नमलङ्घ्य वीर्ये त्वं वैष्णवेश तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वय्येकया पूरितमम्बयैतत् का ते स्तुतिः स्तव्यपरा परोक्तिः। सर्वभूता यदा देवी स्वर्गमुक्ति प्रदायिनी त्वं स्तुता स्तुत एका वा भवन्तु परमुक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदये संस्थिते स्वर्गापवर्गदे देवी नारायणी नमोस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतो शक्ते नारायणी नमोस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणी नमोस्तुते शरणागतदीनार्थ परित्राणपरायणे सर्वस्यार्थे हरे देवे नारायणी नमोस्तुते
हंसयुक्त विमानस्थे ब्रह्माणि रूपधारिणि कौशाम्भः क्षरिके देवे नारायणी नमोस्तुते त्रिशूलचन्द्राहे धरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमोस्तुते मयूरकुक्कुटवृते महाशक्ते धरे अनघे कौमारे रूप संस्थाने नारायणी नमोस्तुते शंख चक्र गदा शारंग गृहीत परमायुधे प्रसीद वैष्णवे रूपे नारायणी नमोस्तुते गृहीतोग्र महाचक्रे दंष्टो धृत वसुंधरे वराह रूपिणी शिवे नारायणी नमोस्तुते नृसिंह रूपेण उग्रेण हंतुं दैत्यान् कृतोद्यमे त्रैलोक्ये त्राण सहिते नारायणी नमोस्तुते किरीटिनी महावज्रे सहस्रनयन उज्ज्वले वृत्रप्राणहरे चैन्द्रे नारायणी नमोस्तुते शिवदूते स्वरूपेण हतदैत्य महाबले घोररूपे महारावे नारायणी नमोस्तुते दंष्ट्राकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणी नमोस्तुते लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टे स्वधे ध्रुवे महारात्रे महाविद्ये नारायणी नमोस्तुते मेधे सरस्वते वरे भूते बाभ्रवे तामसे नियते त्वं प्रसीदेशे नारायणी नमोस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ते समन्विते भयभ्यस्त्राहे नो देवे दुर्गे देवे नमोस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनी नमोस्तुते ज्वालाकरालमत्युग्रं शेषासुरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकाले नमोस्तुते हिनस्ते दैत्य तेजांसि स्वनिना पूर्यया जगत् सा घण्टा पातु नो देवे पापेभ्यो नः सुतानिव असुराश्रिग्वसापङ्क चर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वां नता वयम् रोगान् शेषान् अपहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति एतत् कृतं यत् कदनं त्वयाद्य धर्मद्विषां देवी महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत् प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपे स्वाद्येषु वाक्येषु च का त्वदन्या मम त्वगर्ते अतिमहान्धकारे विभ्रामयते तदतीव विश्वं रक्षांसि यत्रोग्रविशाश्च नागा यत्रारयोदस्यो बलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरे त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेश वन्द्या भवती भवन्ते विश्वाश्रयाये त्वयि भक्तिनम्राः देवी प्रसीद परिपालय नूरिभीतेर्नित्यं यथा सुरवधादधुनैव सद्यः पापानि सर्वजगतां प्रशमं न याशो उत्पातपाकजनितांश्च महोपसर्गान् प्रणतानां प्रसीद त्वं देवी विश्वार्तिहारिणि त्रैलोक्यवासिनामीड्ये लोकानां वरदा भव देव्योवाच वरदाहं सुरगणा वरं यन्मनस्यच्छथ तं वृणुध्वं प्रयच्छामि जगतामुपकारकं देवा ऊचुः सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यम् अस्मद्वैरि विनाशनं देव्योवाच वैवस्वते अन्तरे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवान्यावत्पत्स्येते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तु नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यते रौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तांस्तु दानवान् भक्षयन्त्याशतानुग्रान् वैप्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाडिमी कुसुमोपमाः ततो मां देवताः स्वर्गे मृत्यलोके च मानवाः स्तुवन्तो व्याहरेष्यन्ते सततं रक्तदन्तिकाम् भूयश्च शतवार्षिक्यामनावृष्ट्यामनम्बसे मुनिभिः संस्तुता भूमौ सम्भविष्याम्ययो निजा ततः शतेन नेत्राणां निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजाः सताक्षिमीति मां ततः
ततोऽहमखिलं लोकमात्मदेह समुद्भवैः भरिष्यामि सुराः शाकैर्वृष्टैः प्राणधारकैः शाकम्भरे ते विख्यातिं तदा यास्याम्यहं भुवि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरं दुर्गादेवी ते विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तुष्यन्त्यानम्रमूर्तयः भीमादेवी ते विख्यातं तन्मे नाम भविष्यति यदारुणख्यस्त्रैलोके महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा संख्यै षट्पदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरं भ्रामरे ते च मां लोकास्तदा स्तुष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहं करिष्याम्यरिसंशयम् ॐ जय जय श्री मार्कण्डेय पुराणे सावर्णिके मनमन्त्रे देवी महात्म्ये एकादशः सत्याः सन्तु मम यजमानस्य कामाः श्री जगदम्बार्पणमस्तु। अथ द्वादशोऽध्यायः ध्यानम्। ॐ विद्योद्दाम समप्रभां मृगपति स्कन्धस्थितां भेषणां कन्याभिः करवालकेटविलसा हस्ताभिरासेवितां हस्तैश्चक्रगदाशिखेटविशिखांश्चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे दुर्गां त्रिनेत्रां भजे। ॐ देवी उवाच एभिस्तवश्च मामित्यं स्तुष्यते यः समाहितः तस्याहं सकलां बाधां नाशयिष्याम्य संशयं मधुकैटवनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वद्वदं शुम्भनिशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम महात्म्यमुत्तमं न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्था न चावदाः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनं शत्रुतो न भयं तस्य दस्युतो वा न राजतः न शस्त्रानर्थयोगात् कदाचित् सम्भविष्यति तस्मान्ममेतन्महात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्यायनं हि तत्। उपसर्गान् शेषांस्तु महामारी समुद्भवान् तथा त्रयविदुत्पातं महात्म्यं शमयेन मम यत्रैतत् पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितं बलि प्रदाने पूजायाम् अग्निकार्ये महोत्सवे सर्वं मम तच्चरितम् उच्चार्यं श्राव्यमेव च जानता जानता वापि बलिपूजां तथा कृतां प्रतीक्षिष्याम्यहं प्रीत्या वह्निहोमं तथा कृतं शर्तकाले महापूजा क्रियते या च वार्षिकी तस्यां मम तन्महात्म्यं श्रुत्वा भक्तिस्मन्वितः सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यमत्प्रसादेन भविष्यति न संशयः श्रुत्वा मम तन्महात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान् रिपवः संशयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां महात्म्यं मम शृण्वतां शान्तिकर्मणि सर्वत्र तथा तु स्वप्नदर्शने ग्रहपीडासु चोग्रासु महात्म्यं शृणुयान् मम उपसर्गाः शमं यान्ति ग्रहपीडास्य दारुणाः दुःस्वप्नं च नृभिर्दृष्टं सुस्वप्नपजायते बालग्रहाविभूतानां बालानां शान्तिकारकं संघातभेदे च नृणां मैत्रीकरणमुत्तमं दुर्वृत्तानां शेषाणां बलहानिकरं परं रक्षोभूतपिशाचानां पठनादेव नाशनं सर्वं मम तन्महात्म्यं मम सन्निधिकारकं पशुपुष्पार्घ्यधूपैश्च गन्धदीपैस्तोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्ष्णैरहर्निशम् अन्यैष विविधैर्भोगैः प्रदानैर्वत्श्रेणिया प्रीतिर्मे क्रियते सास्मिन् सकृत्सु चरते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणं तस्मिन् श्रुते वैरीकृतं भयं पुंसां न जायते युष्माभिः स्तुत्यो याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वा शून्ये गृहीतो वा शत्रुभिः सिंहव्याघ्रानो यातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धिं चाज्ञप्तो बध्यो बन्धुदोऽपि वा आघूर्णितो वा बातेन स्थितः पोते महार्णवे पतत्सु चापि शस्त्रेषु संग्रामे वृषदारुणे सर्वबाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन् मम तच्चरितं नरोमुच्येत सङ्कटात् मम प्रभावात् सिंहाद्य दस्युवो वैरिणः स्तः दूरादेव पलायन्ते स्मर्तश्चर्तं मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तर्धीयत तेऽपि देवा निरातङ्काः स्वाधिकारान् यथा पुरा
यजने भागभुजः सर्वे चक्रुर्विनिहतार्यः दैत्याश दिव्या निहते शुम्भे देवरिपौ युधि जगद्विध्वंसिनी तस्मिन् महोग्रे अत्र विक्रमे निशुम्भे च महावीर्ये शेषाः पातालमाययुः एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनं तयै तन्मुह्यते विश्वं सै विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टारिद्धिं प्रयच्छति व्याप्तं तयै तत् सकलं ब्रह्माण्डं मनुजेश्वर महाकाल्य महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैव भवे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रांश्च मतिं धर्मे गतिं शुभाम् ॐ जय जय श्री मार्कंडेय पुराणे सावर्णिके मनमंत्रे देवी महात्म्ये द्वादशः ओम तत्सत् सत्याः सन्तु मम यजमानस्य कामाः श्री जगदम्बार्पणमस्तु। अथ त्रयोदशोऽध्यायः ओम बालार्कमण्डलाभासां चतुर्बाहुं त्रैलोचनां पाशाङ्कुशवराभेतेर्धारयन्तीं शिवां भजे। ओम ऋषिरुवाच एतत्ते कथितं भूप देवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी ययेदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ते चापरे तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता से नृणां भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथः स नराधिपः प्रणिपत्य महाभागं तं ऋषिं संशिताव्रतं निर्विण्णोति ममत्वेन राज्यापहरणेन च जगाम सद्यस्तप्से स च वैश्यो महामुने सन्दर्शनार्थमम्बाया नदीपुलिन संस्थितः स च वैश्यस्तपस्तेवी देवी सूक्तं परं जपन् तौ तस्मिन् पुलिने दिव्याः कृत्वा मूर्तिं महिमयीम् अरहणां चक्रतुस्तस्याः पुष्पधूपाग्नितर्पणैः निराहारो यदाहारो तन्मनस्कौ समाहितौ ददतुस्तौ बलिं चैव निजगात्रा श्रीकुक्षितम् एवं समाराधयतो स्त्रीभिर्वर्षैरेतात्मनोः परे तुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका। देव्योवाच यत्प्रार्थते त्वया भूप त्वया च कुलनन्दन मतस्तत्प्राप्यतां सर्वं परितुष्टा ददामि तत्। मार्कण्डेय उवाच ततो वव्रे नृपो राज्यमविभ्रंशन्यजन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं वव्रे निर्विण्णमानसः मैत्यहमिति प्राज्ञः संविच्यते कारकम्। देव्योवाच स्वल्पेरहोभिर्नृपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपून् स्खलितं तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्देवाद विवस्वतः सावर्णिको नाम मनुर्भवान् भुवि भविष्यति। वैश्यवर त्वया यश्च वरोस्मत्तो विवाञ्छिताः तं प्रयच्छामि स सिद्ध्यै तव ज्ञानं भविष्यति। मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरं बभूवान्तरहिता सद्यो भक्त्या ताभ्यामभीष्टुता एवं दिव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याजन्म समासाद्य सावर्णिर्भविता मनुः एवं दिव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याजन्म समासाद्य सावर्णिर्भविता मनुः क्लीं ओम। जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये त्रयोदशः ओम सत्याः सन्तु मम यजमानस्य कामाः श्री जगदम्बार्पणमस्तु।